यतन्तो योगिनश्चैनं पश्यन्ति आत्मन्यवस्थितं यतन्तोऽप्यकृतात्मानं नैनं पश्यन्ति चेतसा यदादित्यगतं तेजो जगत्भासयते अखिलं यच्चन्द्रमसि अच्चाग्नो तत्तेजो विद्यमामकम् गामाविश्वच भूतानि धारयाम्यह भोजसा कृष्णामि चौषधिः सर्वा सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तम् पचामन्नं च दुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानम् मपोहनं च वैदेश्च सर्वे हरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाभिमौ पुरुषौ लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते